हरि ओं नमः सर्वेभ्यः। अद्य श्रीमद्भगवद्गीतायाः प्रथमभागस्य 33तमदिनं वयं प्रार्थनया आरम्भं कुर्मः। गीताजयन्ती महोत्सवः अस्ति इति कारणेन अद्य सामान्यकक्षा मास्तु वयं विशिष्टां कक्षां कुर्मः इति चिन्तनया मम कक्षा न भवति। यथा भवद्भिः उचितः विषयः यः अस्ति भवद्भिः तमेव विषयम् अत्र भवन्तः प्रस्थापयिष्यन्ति इति अहं मत्वा प्रार्थये। अस्तु, तर्हि वयं क्रमेण वयं गच्छामः। हरि ओं महोदय, नमस्कारः। नमस्कारः। प्रेसेण्टेशन् दातुं शक्यते वा? आम्, धन्यवादः। दृश्यते? हरि ओं। हा, दृश्यते महोदय। अस्तु। हरि ओं, नमस्कारः। सर्वेषां स्वागतं व्याहरामि। भगवद्गीतायाः महोत्सवम् अद्य महोत्सवार्थम् अद्य द्वितीय अध्यायस्य 11-12 श्लोकाभ्यां विषये अहं किञ्चित् विवरणं दास्यामि। दशमश्लोकात् आरभ्य एव शाङ्करभाष्यं दृश्यते। अत्र शङ्कराचार्यः संक्षेपरूपेण इतः पूर्वं किम् अभवत् इति आरभ्य गीतायाः सारम् उक्तवन्तः। प्रथमाध्यायस्य अन्ते अर्जुनः बहुधा विषीदितवान्। युद्धं न करिष्यामि इति उक्त्वा रथात् उपविष्टवान्। शोकसम्पन्नम् अर्जुनं प्रति श्रीकृष्णः उपदेशं कथम् आरब्धवान् इति वयम् अग्रे पश्यामः। द्वितीय अध्यायस्य आरम्भे दृष्ट्वा तु पाण्डवानीकम् इत्यारभ्य प्रथमेषु नवमेषु श्लोकेषु न योत्स्ये इति गोविन्दम् उक्त्वा अर्जुनः तूष्णीं तिष्ठवान् इति अस्ति। प्राणिनां शोकमोहादि संसार विषय बीजभूत दोषाः एव अस्माकं दुःखस्य कारणम्। अर्जुनः राज्य गुरु पुत्र मित्र सहृत स्वजनं सम्बन्धिनः बान्धवादीनां हननं कर्तुं न इष्टवान्। कथं भीष्मम् अहं सङ्ख्ये द्रोणञ्च हननं करोमि इति सः पलायितवान्। अर्जुनेन क्षत्रियधर्मम् आश्रितव्यम्, परन्तु सः युद्धे प्रवृत्तोऽपि युद्धभूमात् पलायनं कर्तुं निश्चितवान्। ऋषिकेशः किमर्थं सेनयोरुभयोर् मध्ये स्थापितवान् इत्युक्ते सः अर्जुनं सर्वे जनान् द्रष्टव्यम् इति चिन्तयित्वा एव सः तत् कृतवान्। भीष्मः तु द्रोणः ते सर्वे मनुष्याः इति बान्धवाः इति एव अर्जुनः चिन्तितवान्। तेषां हननं कर्तुं स न इष्टवान्। परन्तु अत्र भगवान् क्षत्रियधर्मः कः परधर्मः कः इति विषये सः उपदेशं कर्तुं निश्चितवान्। किमर्थं प्रहसन्निव भगवान् उपदेशम् आरब्धवान् इत्युक्ते सः चिन्तितवान् अर्जुनः केवलं मनुष्यरूपेण एव पश्यति, अहं तु आत्मज्ञानं तं बोधयामि इत्येव भगवतः आशयः। श्लोकं पश्यामः। श्रीभगवानुवाच अशोच्यानन्वशोचस्त्वं प्रज्ञावादांश्च भाषसे कथासु न गतासुश्च नानुशोचन्ति पण्डिताः। शाङ्करभाष्ये अशोच्याः इत्युक्ते न शोचाः। भीष्मद्रोणादयः सद्वत्वात् परमार्थस्वरूपेण नित्यत्वाच्च अशोच्याः एव आत्मदृष्ट्या नित्याः। अन्वशोचः इत्युक्ते तेषां विषये शोकं करोति अर्जुनः। म्रियमाणः तु तेषां शरीरः एव, न तु तेषाम् आत्मा। बुद्धिमतामिव वचनानि भाषसे प्रज्ञावाद इत्युक्ते बुद्धिमतां वचनानि
अर्जुनः भाषते परन्तु तत्र तु विरोधभावः अस्ति। पण्डिता इव सः भाषते परन्तु उन्मत्त इव मौढ्यं पाण्डित्यं च उभयोः मध्ये किं विरोधभावः अस्ति तत् अर्जुनः प्रकटयति। तत एव भगवान् उवाच इति अद्य आरभ्य एव भगवान् उपदेशं कृतवान् आत्मज्ञानं बोधितुमेव। तत एव तत् श्लोकं तदनन्तरं श्लोकद्वयं 12 श्लोकः अपि उपक्रमश्लोकः श्लोकमिति वयं वयं वक्तुं शक्यते। श्लोक 12 श्लोकः न त्वेवाहं जातु नासं न त्वन्नेमे जनाधिपाः न चैव न भविष्यामः सर्वे वयमतः परम्। अत्र तु भगवान् उक्तवान् नेवर् वास् देयर अ टैम् व्हेन् ऐ डिड् नाट् एक्सिस्ट्। तत् किं भगवान् सर्वदा अस्ति एव, ऐ एम् आल्वेस् इन् एक्सिस्टेन्स्। तदेव वयं सर्वे अपि सर्वदा स्मः। never we are not there nor shall any of us cease to be in the future. भविष्यत्काले एव वयं सर्वे भविष्यामः इत्येव भगवान् वक्तुम् इष्टवान्। एतदेव प्रतिषेधद्वयं, दट् इस् डबल् निकेशन्। भगवान् उक्तवान् कदाचित् नासमिति तु नैव। इत्युक्ते किम्? अहं सर्वदा अस्मि इत्येव। कदाचित् न आसम् इति तु नैव, नैव इत्युक्ते अहं सदा सर्वदा अस्मि इत्येव। त्वं न आसीः इति तु नैव, त्वमपि आसीः एव, न आसि इति नैव, न आसि इति नैव इति अध्याह्रियते श्लोके। तत् सर्वत्र योजनीयमेव। वयं सर्वे नास्म इति तु नैव, वयं सर्वे आस्मः एव, न आस्मः इति नैव। अतः भगवान् उक्तवान् शरीरदृष्ट्या न पश्यतु, आत्मदृष्ट्या वयं सर्वे सर्वदा भविष्यामः न च भविष्यामः इति तु नैव। तत्र भगवान् स्ट्रेस् कृतवान् इति निश्चयेन आत्मदृष्ट्या एव ज्ञातव्यम्। अतः इत्युक्ते देहान्ते शरीरत्यागात् अनन्तरं भीष्मद्रोणादीनां मृत्युकाला परमपि ते नित्याः एव, जीवितः एव। मृत्योः अनन्तरं च वयं सर्वे न भविष्यामः इति तु न, सर्वदा त्वमसि एव। शरीरजन्मात् प्राग् वयम् आसीः, त्वम् आसीः, आसीत् एव इति भगवान् उक्तवान्। आत्मा नेवर् डैस्। तदेव सः actual तात्पर्यम् is only the body leaves this soul at the end of this janma. The atma waits for gaining entry into the next shariram, which is done by God Almighty, who is always there. So abhavarahitah aham iti Bhagavan uktavaन्। एवमेव एतत् श्लोके उक्तमस्ति। धन्यवादाः सर्वेभ्यः। धन्यवादः भगिनी। नमस्ते महोदय। द्वितीयो अध्याय श्लोकः 14। I'll just read out the sloka. Matra sparsha tu kaundeya hitosana sukha dukkadaha agamapayino nityaha anityaha santitikshasva bharata. Now I'll give a brief the vyakya about this. Bhagavan vadati हे कुंती पुत्र अर्जुन मात्रा स्पर्शाः अतः इंद्रियाणां विषये सह संयोगः भवन्ति। दे एक्सिस्ट इन पेयर्स। अर्थात शीत उष्णं सुख दुःखं च ददाति।
Yata ritavaha, that is seasons, agachanti gachanti cha, tataiva ete bhavaha api agachanti gachanti cha, te anityaha santi. Ataha Bhagavan vadati, he Arjuna, tan sarvan sukha dukkan sahanam kuru. They come in pairs, so you have to put up with it. They have a beginning and an end. They are finite. Anitya santi, he says. It is wisdom to face it meekly, and then it will, as it comes, it will go away. As the weather comes and goes, so also this will pass away. Then sloka Panchadasha sloka Yam hina vyatayantyete purusham purusharshaba samadukka sukham dhiram somruta tattvaya kalpate. Bhagavan vadati, he naranam shreshtaha Arjuna yam dhiram purusham arthat dhairyavantam janam ete sukha dukkani na pedayanti. Ya purushaha sukhe dukhe cha samabhavaha asti saha eva mokshaya yogya bhavati. The summary of this is sukha dukkha samvedana vichalitam vina sahanam kuryat. Ya purushaha dvandvaihi aprabhavitaha samabhave tishtati saha eva moksham praptum shaknoti. So they come in pairs, and we have to, they'll pass away. So it is best, the wisest thing is to put up with this, and because everything is temporary, everything is anitya, it is not going to be there forever. So this is what I learned. I mean, in brief, I am telling about what I could gather from these two slokas. If there is time, I will just mention one word about that Kaivartaka. Kaivartaka is a person who navigates boat of ferryman. It could be even a navika. It could be called a navika. But here in this Dhyana sloka, it is called Kaivartaka. What it means is Ke vartate, that which lives in water is called Ke vartaha. That is Jalachara Jantuhu. They are called Ke vartaha. Tan hanti iti kaivartaka, and the one who kills this is called a kaivartaka. Ordinarily, a navika will only navigate the boat, but here you have to put up with the situations. So he says the great war, this great war, Kurukshetra war, was full of people who behaved like fierce animals. Each member of the Kaurava group was some kind of a hindrance to the Pandavas. So the deeper meaning here is river is like life or a crisis. Life or any, it is like a turbulent river full of dangers like wild creatures, whirlpools, sharp rocks, alligators, or slushes that drags one into the water. Each Kaurava warrior represents some danger. With the Lord's guidance, we can cross these troubles. Life is also a river of challenges that keep flowing. The life keeps going, but as it flows, it gives us a lot of problems. It gives us struggles, and it affects relationships. It gives financial worries, etc. It is best to hand over the boat to the Lord to navigate and reach us to our destination safely. That is, we do wholeheartedly and fully we do Krishnarpanam. Dhanyavada Mahoday. अस्तु, धन्यवादः भगिनी. नमः सर्वेभ्यः. प्रथमं गुरुं नमस्करोमि. मम क्रमः अस्ति द्वितीयोऽध्यायस्य 16 श्लोकः. नासतो विद्यते भावः नाभावो विद्यते सतः उभयोरपि दृष्टोऽन्तः तयोस्तत्त्वदर्शिभिः. महोदय, अत्र अस्मिन् श्लोके सत् असत् विषयोः विवरणं यदस्ति तस्य विषयं तत्त्वदर्शिभिः दृष्टः.
परन्तु अत्र भवान् उक्तवान् यः तद्विषयं जानाति सः तत्त्वदर्शिनी इति वयं स्वीकुर्मः। अस्तु, यदस्ति तत् सत्, यद् नास्ति तत् असत्। भाष्यकाराः विवृतवन्तः तयोः विषयोः अवगमने विभागं कृत्वा एवं अवगन्तुं शक्यन्ते। वस्तुतः वयं सर्वे चिन्तयामः, मनुष्याः सर्वे चिन्तयन्ति किं भवति, तत् सत् किम् असत् किम्। प्रथमम् एवं भवति, यद्यद् अस्माभिः इन्द्रियैः अनुभूयते तद् अस्ति, अस्तित्वं तत्रैव अस्ति। एवम् उदाहरणमेवं पुस्तकस्य अस्तित्वम् अस्ति इति चिन्तयामः। किमर्थं यत् वदामः नेत्रैः दृश्यते, नेत्रे शब्दं भवति, एवं श्रोत्रैः एवं यद्यद् अनुभूयते तदेव सत् एवं चिन्तयामः। परन्तु ज्ञानं न दृश्यते इति असत्। यद् दृश्यते तत् सत्, यद् न दृश्यते तद् असत् एवं चिन्तयामः। भवान् इतोपि एकम् उदाहरणं दत्तवान् आसीत्, शशः शृङ्गं, शशः वा मनुष्यः वा कोऽपि भवेत्, शृङ्गं न दृश्यते न श्रूयते। एवं यथा प्रमाणानि षट् सन्ति, प्रत्यक्ष अनुमान उपमान अर्थापत्ति अनुपलब्धिः शब्द लौकिक वैदिक शब्दः एवं। परन्तु तेषु कुत्रापि न श्रुतमस्ति शशः शृङ्गमस्ति, मनुष्यः शृङ्गमस्ति एवं। ततः तद् असत् एवं चिन्तयामः। परन्तु विपरीतं किम् उक्तमासीत्, शास्त्रैः एवं न उक्तं, विरुद्धमेव शास्त्रैः उक्तमासीत्। यथा भवता बहुवारं उक्तं, गीतायाः श्लोकस्य अवगमनं भाष्यकारैः यथा प्रतिपादितं तथा एव स्वीकर्तव्यम्, अवगन्तव्यम्, अनुसरणीयं, स्वस्य भावान् न एवं। अतः वस्तुतः पूर्वोक्त पुस्तकं वा वृक्षं वा शब्दं वा तान् अपवाददृष्ट्या सत् असदयोः भावं शास्त्रप्रमाणेन एव स्वीकर्तव्यम्। यथा अत्र अस्मिन् सन्दर्भे तस्य चिन्तनमपि किञ्चित् योजयित्वा अहं प्रयासं करोमि महोदय। मृत्तिका अस्ति, घटः अस्ति, घटः नाशनं भवेत्, नष्टः भवेत्, परन्तु तस्य मूलकारणं किमस्ति, मृत्तिका, तस्य नष्टः न। अतः यत् घटः दृश्यते प्रथमं सत् इति चिन्तयामः, परन्तु तावत् नास्ति। घटः नष्टः भूत्वा अपि मृत्तिका विद्यते, घटः न विद्यते। एवं इतोपि वयं स्वीकुर्मः तर्हि, यथा स्वर्णम् आभरणम् एवं आभूषणानि नष्टानि भवन्ति, परन्तु स्वर्णं न, तेषु स्वर्णं न। इतोपि एकम् उदाहरणं मम मनसि अस्ति महोदय। स्वस्य स्वभावः, स्वस्य स्वरूपं किमस्ति, तस्य नष्टं कदापि न भवति। यथा अग्निं स्वीकुर्मः, जलं स्वीकुर्मः। अग्नेः स्वस्य स्वभावः उष्णता। जलं यदि वयं उष्णीकर्तुं प्रयत्नम् उष्णीकृत्वा जलमपि उष्णजलं भवति, परन्तु किञ्चित् समयानन्तरं जलस्य उष्णं तस्मिन् न भवति, परन्तु अग्नेः उष्णं शाश्वतं नित्यम् अस्ति। जलस्य उष्णम् अग्नेः स्वीकृतमस्ति, अतः तस्मिन् सन्दर्भे जलस्य उष्णता अनित्यम्, अग्नेः उष्णता नित्यम् इति भवति। सो यद् नित्यम् अस्ति तत् सत्यं, यद् अनित्यम् अस्ति
तत् मिथ्या। मृत्तिका सत्यं, घटः सत्यम्, अग्नेः उष्णता सत्यं, जलस्य उष्णता अनित्यम्। एवं तत् यतः उष्णः तत् न क्षीयते अग्नेः। एवं तथा एव ब्रह्म सत्यं, जगत् मिथ्या। एवं यैः जनैः एवं दृष्टः भवति ते जनाः वस्तुतः तत्त्वं वेदविदः भवन्ति। तत्त्वदर्शिभिः अनयोः भेदः दृश्यते। ते एव द्रष्टुं शक्यन्ते। ये शक्यन्ते ते तत्त्वदर्शिनः। यैः शक्यते, यैः तत्त्वदर्शिभिः शक्यते, तदेव सतयोः भेदः इति उक्त्वा अहं विरमामि महोदय। वस्तुतः सिद्धातुनः अस्मि। परह्यः मम गृहे गीतापारायणं गीताजयन्तेः सन्दर्भे अभवत्, अतः किञ्चित् व्यस्ता अस्मि। अवसरस्य कृते धन्यवादाः महोदय। सर्वेभ्यः धन्यवादाः समर्पयामि। धन्यवादाः महोदय। धन्यवादः भगिनी, उत्तमम् आसीत्। नमो नमः। श्रीमद्भगवद्गीतायाः द्वितीय अध्यायस्य 19 श्लोकः अस्ति। य एनं वेत्ति हन्तारं यश्चैनं मन्यते हतम् उभौ तौ न विजानीतः नायं हन्ति न हन्यते। भगवान् श्रीकृष्णः आत्मज्ञानं बोधयन् अस्ति। आत्मा अविनाशी, सर्वव्याप्तः, अप्रमेयः च इति आत्मनः लक्षणानि उक्तानि सन्ति। कुत्र उक्तं? वेदेषु, शास्त्रेषु उक्तम्। इत्युक्ते आत्मज्ञानतत्त्वं श्रीकृष्णात् पूर्वमपि आसीत्। कृष्णस्य वचनं न, अपि तु वेदात् आगतम् इति ज्ञायते। प्रकृते श्लोके वर्तमानं वाक्यम् उभौ तौ न विजानीतः नायं हन्ति न हन्यते इति कठोपनिषदः वाक्यम्। अतः मन्त्रत्वेन स्वीक्रियते अयं श्लोकः। श्लोकस्य भावार्थः आत्मा अकर्ता, आत्मा अभोक्ता इत्येव। यः आत्मानं हन्तारं वेत्ति इत्युक्ते आत्मा हन्ता अस्ति, हननक्रियायाः कर्ता अस्ति इति यः चिन्तयति, नो चेत् यः आत्मानं हतं मन्यते, हतम् इत्युक्ते क्रियायाः फलं, तौ उभौ अपि अविवेकिनौ। अस्तु, कः कर्ता इति पश्यामः। यः कर्म करोति सः कर्ता। कर्ता यदि कर्म करोति तदा कर्मणः फलं भवति। कर्मणः फलं द्विधम् उक्तं वर्तते शास्त्रे, दृष्टम् अदृष्टं चेति। तत् कर्मणः फलं यः अनुभवं करोति सः भोक्ता इति उच्यते। इदानीं दृष्टफलं नाम किम्, अदृष्टं फलं नाम किम् इति जानीमः। साक्षात् अनुभूयते यत् तत् दृष्टं फलम् इति उच्यते। उदाहरणार्थं कश्चन पिपासार्दितः अस्ति, तस्मै जलं दीयते देवदत्तेन, तर्हि देवदत्ते तृप्तिः भवति, पिपासार्दितस्य तृष्णापगता भवति। एते उभे अपि दृष्टं फले। दृष्टं फलं कस्यचिदपि भवितुमर्हति। अदृष्टं फलं तदस्ति यत् साक्षात् न अनुभूयते, किन्तु तत्फलम् अग्रे भविष्यति। पुण्यं पापं वा अदृष्टफलम् इति उच्यते। पूर्वोक्त उदाहरणे जलदानेन देवदत्तेन पुण्यं फलं प्राप्तम्। अदृष्टफलस्य भोक्ता केवलः तस्य कर्मणः कर्ता एव भवति, न कश्चन अन्यः। यथा धेनुसहस्रेषु वत्सः मातरं प्रति गच्छति, तथैव अदृष्टं फलमपि कर्तारमेव प्राप्नोति। पूर्वमेव वयं पठितवन्तः, कर्तृकर्मत्वविरोधत्वात् आत्मनि कर्तृत्वं वा कर्मत्वं वा न भवति इति। अयम् आत्मा कार्यं किमपि न करोति, अतः आत्मा अकर्ता। कार्यं न करोति, अतः तस्य कर्मणः फलमपि न जायते। यदि फलं नास्ति तर्हि तस्य भोक्ता अपि न भवति, अतः आत्मा अभोक्ता। अनात्मा कर्ता भवति, अनात्मा भोक्ता भवति।
तर्हि इदानीं मनसि प्रश्नः आयाति, विना आत्मानं शरीरस्य कथं कर्तृत्वं भोक्तृत्वं वा भवति? जीवात्मनः इत्युक्ते प्रतिबिम्बचैतन्यस्य कर्तृत्वं प्रतिबिम्बचैतन्यस्य भोक्तृत्वं वा भवति इति अस्मिन् स्तरे ज्ञातव्यम् अस्माभिः। अत्र युद्धप्रसङ्गत्वात् हननक्रिया स्वीकृता भवति। या कापि क्रिया वा भवतु तस्याः क्रियायाः आत्मा कर्ता अपि न, कर्म अपि न. So for Arjuna it is Hantaram, for me it is speaker, for you it is the listener. Are you listener? No, Bhagini. Never. I never listen to anything. I know that and I'm not talking about it. But in this context, he who thinks he is the killer or the killed, both have not understood. For this Atma, the self cannot kill as it is beyond mind and body. Neither can it be killed as it is beyond mind and body. So it is neither the speaker nor the listener. When we identify or think of ourselves as body or mind, we naturally become the karta and the bhokta, the doer and the enjoyer. Agre, vimsham shlokam pashyamah. न जायते म्रियते वा कदाचित् नायं भूत्वा भविता वा न भूयः अजो नित्यः शाश्वतोऽयं पुराणः न हन्यते हन्यमाने शरीरे. कठोपनिषदि यद्वाक्यं प्रयुक्तं तदेव अत्रापि प्रयुक्तम्. अतः मन्त्रत्वेन एनं श्लोकमपि स्वीक्रियते. अयं नाम आत्मा. वा इति पदं चार्थे प्रयुक्तं वर्तते अस्मिन् श्लोके. अयम् आत्मा कदाचित् न जायते, नेवर वाज इट born. अयम् आत्मा कदाचित् च न म्रियते इति स्वीकर्तव्यम्. अग्रे वा शब्दप्रयोगत्वात् द्विधा अन्वयः कर्तुं शक्यते. अयम् आत्मा भूत्वा भूयः न भवति भविता इति न. आत्मा प्राक् आसीत् पुनः अग्रे न भविष्यति इति न. यत् पूर्वम् आसीत् अग्रे न भविष्यति तत् उच्यते मरणम्. किन्तु अत्र साक्षात् उक्तम् आत्मा न म्रियते इति. अयम् आत्मा न भूत्वा इत्युक्ते आत्मा अभूत्वा पुनः भविता इति न. आत्मा पूर्वं न आसीत् पुनः अग्रे भविष्यति इत्यपि न. यत् पूर्वम् अभूत्वा अग्रे अस्तित्वं प्राप्नोति तत् जननम् इति उच्यते. साक्षात् अत्र उक्तम् आत्मा न जायते इति. शरीरे हन्यमाने अपि न च हन्यते इत्यत्र सति सप्तमी प्रयोगः कृतः वर्तते. यद्यपि शरीरस्य नाशः भवति तथापि आत्मा न नश्यति इति अर्थः. अत्र एकमेव विषयः त्रिवारं प्रोक्तः. न जायते म्रियते वा कदाचित्, पुनः नायं भूत्वा भविता वा न भूयः, पुनः अजो नित्यः, अजः न जायते इति अजः, यस्मात् न म्रियते तस्मात् नित्यः. अतः पुनरुक्तिदोषः भवति वा इति प्रश्ने उत्तरम् अस्ति न. पुनरुक्तिदोषः न. विषयः गभीरः वर्तते, अतः भगवता त्रिवारम् उक्तम्. अस्मिन् मन्त्रे षड्भावविकाराः लौकिकवस्तुविक्रियाः आत्मनि प्रतिषिध्यन्ते. अस्ति, जायते, वर्धते, विपरिणमते, अपक्षीयते, नश्यति चेति षड्विकाराः. एते आत्मानः न भवन्ति, वस्तुनः शरीरस्य वा षड्विकाराः भवन्ति. आद्यन्तयोः विक्रिययोः प्रतिषेधे सर्वाः अपि विक्रियाः प्रतिषिद्धाः भवन्ति. तथापि मध्ये विद्यमानानां विक्रियाणां प्रतिषेधः कर्तव्यः. So when the first and the last are denied, everything in between is also denied, but still whatever is in the middle is also being denied and it's given. Ajah ityukte na jayate iti ajah, atma ajah, nityah, trishu kaleshu vartate, nasharahitah, atma na nashyati, atma nityah.
शाश्वतः सर्वदा अस्ति, शश्वतभावः शाश्वतः। अपक्षयरहितः इत्यर्थः। आत्मनः अवयवाः न सन्ति, गुणाः अपि न सन्ति। आत्मा निरवयवः, आत्मा निर्गुणः च। निरवयत्वात् निर्गुणत्वात् आत्मा शाश्वतः। पुराणः, पुरा अपि नवम् इत्युक्ते यथा आरम्भे आसीत् अधुनापि तथैव अस्ति, न अपचीयते, नथिंग एड्स ऑन टू इट, वर्धनं न जातम्। आत्मा पुराणः, न हन्यते। हन्ति इति विपरिणमं सूचयति। आत्मनः विपरिणामः नास्ति, अतः न हन्यते। So the self is devoid of all kinds of changes. So both of them do not know. Ubhautau na vijanitah. This is how the present mantra is connected to the previous mantra. Okay. So this is all about the 19th and the 20th verse. Now, why did I choose this? So my biggest challenge is to let go of the kartritva bhava. I feel that constantly doing mananam of this verse, or rather these two verses, will help overcome this hurdle in the path of my spiritual progression. Also in the Bhagavad Gita, I love to chant the verses that are in Trishubh Chandas. Plus the fact that these two are considered as mantras and both verses are connected. So all these made me choose these two verses. Dhanyavadaha, Mahodaya. Dattavakashaya. अस्तु धन्यवादः भगिनी, उत्तमम्। हरि ओम् महोदय। ओम श्री कृष्णाय परमात्मने नमः। नमस्ते महोदय, नमः सर्वेभ्यः। गीता जयंती महोत्सव संदर्भे सर्वेषां स्वागतम्। मम नाम रमा। श्रीमद्भगवद्गीता मम अत्यंत प्रीतिपूर्वकं शास्त्रमस्ति। भगवद्गीतायाः श्रवणेनैव मम मनसि शान्तिः उत्साहं जनयति। मया भगवद्गीतायाः व्याख्यानम् आङ्ग्लभाषायां तथा तमिळभाषायामपि श्रुतं, किन्तु प्रप्रथमम् अशोकमहोदयेन संस्कृतभाषायां श्रोतुं सन्दर्भः प्राप्तः। अस्मिन् स्तरे सर्वे श्लोकाः महोदयस्य महत्त्वप्रयत्नेन वा वयं सर्वे श्रोतुं भाग्यं प्राप्नुमः। गत 9 मासपर्यन्तं प्रति आदिवारं प्रातःकाले गीताध्ययनं बहु आह्लादकरं खलु। मन्दधी अपि अहं धैर्यं प्राप्य व्रीडां विहाय मम मनसि उत्पन्नानां विषयान् इदानीं वक्तुम् उद्युक्तमस्मि। दोषाः क्षन्तव्याः। भगवतः श्रीकृष्णस्य स्वयं मुखपद्मात् विनिसृतमिदं गीतं संसारमलनाशनम् इति वयं महोदयात् बहुवारं श्रुतम्। गीतायाः प्रथमः उपदेशः आत्मशरीरभेदः। प्रथमाध्याये अन्तर्भूय अर्जुन विषादं शान्तयितुं द्वितीयाध्याये आत्मनः औन्नत्यं बोध्यते गीताचार्येण। तस्मात् 30तमतः 22पर्यन्तम् अपि मुख्यान् विषयान् चर्चितमस्ति। एकैकम् इदानीं स्वीकृत्य कथमिति पश्यामः। तद्विषये अहं पूर्वस्मिन् भगिन्याम् अनुवर्तयामि। कठोपनिषदः स्वीकृतम् इदं श्लोकं मन्त्ररूपेण
विद्यते। श्लोकं पठामः। न जायते म्रियते वा कदाचित् नायं भूत्वा भविता वा न भूयः अजो नित्यः शाश्वतोऽयं पुराणः न हन्यते हन्यमाने शरीरे। भावार्थः विद्यते आत्मनः कदाचित् न जन्म न मृत्युः न च एकदा भूत्वा कदापि न निवर्तते। अजः नित्यः अमृतः शरीरे हते सति न हन्ति अयम् आत्मा। That is, for the soul there is never birth nor death, nor having once been does he ever cease to be. Is four important qualities. Atma is brought in this sloka. He is unborn, eternal, ever existing, undying, and prenatal. 5. So he is not slain when the body is slain. Sri Krishna explaining Atma Tattva says that Atma never takes birth nor dies because the birth or death happens only to the body and not for Atma. A child, youth, old age, etc. In all these stages, only the body changes, but with the same Atma. For example, we can say the life of a normal being is about 100 years. More than that is of Devas, and much more than that is Brahma. Even that Atma of Brahma never takes birth nor dies. Only the Brahman, the supreme higher power, is ever existing. Each and every Atma being part and parcel of that Brahman, who never takes birth nor dies. This is the outcome of the sloka. The rest of the things Bhagini already told, so I don't want to repeat. Sarveshu deveshu sarvaihi anubhuyamane janma marane kadachidapi atmanam na sprishataha ayam kalpadau bhutva bhuyah kalpante cha na bhavati इत्यपि न। अतः अयम् आत्मा अजः नित्यः शाश्वतः। अतः शरीरे हन्यमाने अपि न हन्यते अयम् आत्मा। अयम् आत्मा पूर्वमासीत् पुनः अग्रे न भविष्यति इति न, अथवा अयं पूर्वं न आसीत् पुनः अग्रे भविष्यति इत्यपि न। यद्यपि शरीरः नश्यति तर्हि आत्मा कदापि न नश्यति। आत्मा षड्भाव विकाररहितः, परन्तु अनात्मा शरीरः षड्भाव विकारसहितः। यत्किञ्चित् वस्तुनः षड्भाव विकारः भवत्येव खलु, तादृशविकाराः आत्मनः न भवन्ति। वस्तुनः षड्भावविकाराः के सन्ति चेत् अस्ति, दट् इस् गर्भस्थितिः, जायते टेक्स् बर्त्, वर्धते ग्रोस्, परिणमते चेञ्जस् आर् मोडिफैस्, अपक्षीयते डिकेस्, नश्यति डिस्ट्राय्स्। अयमात्मा अजः, we will take one by one. अजः जन्म रहितः, unborn, नित्यः eternal, शाश्वतः permanent, अवयवत्वात् निर्गुणत्वात् च अपक्षय रहितः, अतः शाश्वतः। It does not decay over a period of time, but it does not have
any avayava, because it does not have any avayava or guna. Asya avayava rahitatvat guna rahitatvat cha ayam shashvatah iti. Agre Puranaha, the oldest. Pura api navaha iti shastre uchyate. It is old yet and new. Yatha आरम्भे आसीत् तथैव अद्य पर्यन्तम् अस्ति इति न, तस्य वर्धनं न जातम्. तादृशः आत्मा न हन्यते न हन्यमाने. इत्युक्ते शरीरे हन्यमाने अपि न हन्यते अयम् आत्मा. That is, even when the body tends to die, this atma never dies. एकविंशति श्लोकं पठामः. वेदाविनाशिनं नित्यं लयेनमजमव्ययं कथं स पुरुषः पार्थ कं घातयति हन्तिकम्. भावार्थः किमस्ति चेत् अविनाशम् अजातं नित्यम् अधिकारी च इति ज्ञात्वा ओ पार्थ कथं कञ्चित् हन्ति कञ्चित् वधं वा जनयति. सः येनम् अविनाश्यम् अजातं नित्यम् अधिकारी च इति ज्ञात्वा कथं किञ्चित् हन्ति किञ्चित् वधं वा जनयति इति श्रीकृष्णेन पृच्छति. That is how Partha, how can a person who knows that the soul is indestructible, unborn, eternal and immutable, kill anyone or cause anyone to kill? Sahajnani akarayata abhojayata. पूर्वस्मिन् श्लोके वयं श्रुतं भगिन्या. Akarta abhokta च इति. So that intellect does not do anything nor enjoy anything. एवं अविनाशित्वेन अजत्वेन च नित्यं येनम् आत्मा इति यः पुरुषः वेद सः पुरुषः देव मनुष्य तिर्यक् स्थावर शरीर अवस्थितेषु आत्मसु कम् अपि आत्मानं कथं घातयति, कं वा कथं हन्ति, कथं नाशयति, कथं वा तत् प्रयोजकः भवति इति अर्थः. एतान् आत्मनः घातयामि हन्मि इति अनुशोचनम् आत्मस्वरूप अज्ञानमूलम् एव इति अभिप्रायः. अग्रिमश्लोकं पठामः. वासांसि जीर्णानि यथा विहाय नवानि गृह्णाति नरोपराणि तथा शरीराणि विहाय जीर्णानि अन्यानि संयाति नवानि देहि. भवतः यथा पुरातनानि त्यक्त्वा नूतनानि वस्त्राणि धारयति तथा एव आत्मा पुरातनं निष्प्रयोजनं च त्यक्त्वा नवीनं शरीरं स्वीकुर्वति. That is, as a person puts on new garments, giving up old ones, similarly, the soul accepts new material bodies, giving up the old and useless ones. अत्र महोदयेन शरीरत्रयस्य प्रस्तावः दीयते. एकमस्ति कारणशरीरम्. इत्युक्ते पुण्यपापादिकर्मफलायतनमेव कारणशरीरम् इति उच्यते. तस्मादेव केषाञ्चन पुण्यपापादीनां प्रफलत्वात् सूक्ष्मशरीरं भवति. द्वितीयं सूक्ष्मशरीरं, तृतीयं तस्मात् स्थूलशरीरं जायते. That is, when we perform any action, it's adrishta phalam karana shariram.
it gets accumulated as sanchita karma. From this, a handful of karma, which is called prarabdha karma, is allotted for one particular janma, and that is sukshma sarira. Yat phalam asmat anubhavaniyam asti tadanusaram स्थूल शरीरम लभ्यते इति ज्ञातम्. When this handful of karma gets over, then this sharirasya nashah bhavati. Based on the punya and papa, one earns during this birth and with another handful of karmas from our sanchita karma, our next birth is decided. तदेव मम ज्ञानम् अस्ति एतावता विषये. इतोपि स्वल्पं वक्तुमिच्छामि. In Vishishtadvaita, that is why Prapatti or Sharanagati is the unique option. Bhaginya Krishnan Gata Kakshayam कर्म फल त्यागम कर्तृत्व बुद्धि त्यागम ममता त्यागम कथम possible, how is it possible? Then the only solution Sister Advaitam gives is to surrender completely to the Supreme and follow karma phala tyagam, kartritva buddhi tyagam, mamata tyagam, etc., which leads to moksha. Tadeva agrima sloka, which is going to be explained by Mahodaya in the next class. Karmanyevadhikaraste na phaleshu tadachana na karma phala heturbhodho na te sangosta karmani. So that is Mahodaya's part. We will do it in the next class. So I'm going to add one more minute to this. मम संस्कृताध्ययनम् अकस्मादेव आरब्धम्. 6-7 वर्षपूर्वं यदा अहम् अमेरिकायाम् आसीत् मम पुत्रेण सह, तदा मम पुत्रात् अशोकमहोदयस्य एकं वाट्सप् सन्देशं प्राप्तं. तद्वारा महोदयस्य प्रथमस्तरछात्राणां कृते संस्कृतशिक्षणम् आरभ्य एकैकं सोपानम् उत्तीर्य इदानीम् अत्र स्थितोऽस्मि. मह्यं संस्कृतभाषावर्धनज्ञानं प्रदाय भवते पुनरपि बहु बहु धन्यवादः महोदय. धन्योऽस्मि. समाप्तम्. धन्यवादः भगिनी, उत्तमम् आसीत्. नमस्कारः महोदय, सुप्रभातम्. सुप्रभातम्. प्रथम द्वितीय श्लोकौ अहं किञ्चित् वक्तुं प्रयत्नं करोमि. तत्र मम मुख्यविषयम् अस्ति धृतराष्ट्रस्य अत्र मनस्थितिः कथमस्ति, तथैव तस्य ज्येष्ठपुत्रस्य दुर्योधनस्य अपि कथमस्ति इति मुख्यविषयः भवति. परन्तु श्लोकं स्वीकृत्य एव अहं वदामि महोदय. अस्तु, चिन्ता नास्ति. प्रथमश्लोकं धर्मक्षेत्रे कुरुक्षेत्रे समवेतायुत्सवः मामकाः पाण्डवाश्चैव किमकुर्वत सञ्जय इति अत्र धृतराष्ट्रस्य पृथ्वीपतेः प्रश्न अस्ति सञ्जय प्रति. सञ्जय धृतराष्ट्रस्य सचिवः वा सारथी वा इति परममित्रमपि तत्र यदा कदा वयं जानीमः. परन्तु इदानीं सः धृतराष्ट्रस्य समीपे
स्थित्वा धृतराष्ट्रस्य एतत् प्रश्नं प्रति वदिष्यति। इदानीम् अहं किञ्चित् धृतराष्ट्रस्य मनस्थिति किम् अस्ति, किमर्थं सः 11 दिने यदा युद्धं अभवत् प्रारम्भतः 11 दिने इति किम् एतत् पृच्छति इति मुख्यविषयः। अत्र धृतराष्ट्रः वयं जानीमः सः व्यासस्य अम्बालिका, ते द्वयोः पुत्रः अस्ति, प्रथमपुत्रः ज्येष्ठपुत्रः। सः जन्मतः अन्धः, परन्तु इदानीं सः तस्य बुद्धिः अपि अन्धः इति अत्र एतत् तर्काणं कथम् अहं दृढतः वदामि इति प्रश्नः भवति। एषः ज्ञानी, युद्धे अपि निपुणः, परन्तु तस्य शरीरे एतत् अन्ध चक्षोः अपाङ्गः, अतः सः लोकं न दृष्ट्वा अपि सर्वं जानाति। परन्तु यथा सः तस्य अनुजस्य अधिकारं राज्यं प्रति भीष्मतः प्राप्तः, ततः आरभ्य तस्य मनसि तस्य अनुजस्य प्रति वा अनुजस्य पुत्राणां प्रति वा परिवारं प्रति वा क्रोधः अस्ति इति मम चिन्तनम्। अहं न वदामि एतदेव सत्यमिति, परन्तु दृढतः अहं चिन्तयामि धृतराष्ट्रस्य बुद्धेः तत्र बुद्धौ कुतः कल्मषम् आगत इति प्रायः सः प्रथम आरम्भे सः न राज्यभारं न स्वीकृतवान्, तत् अधिकारं तस्य अनुज प्रति भीष्मः दत्तवान् या श्रेष्ठजनाः मिलित्वा दत्तवान् इति तस्य मनसि क्रोधः आसीत्। यदा यदा समयः जातः अनन्तरं बहवः विषयाः वा बहु परिमाणानि अत्र अभवन्, तद् इतोपि तस्य मनसि क्रोधः दिने दिने वर्धनं प्राप्तः। अतः यथा सः पाण्डोः मृत्युः अभवत्, धृतराष्ट्रः राज्यभारं प्राप्तवान्, ततः आरभ्य प्रतिदिनं तस्य मनसि पाण्डुपुत्राणां प्रति किमपि अन्य चिन्तना अस्ति। इत्युक्ते यथा तस्य ज्येष्ठपुत्रः दुर्योधनः किञ्चित् दिनदिने पाण्डुपुत्राणां प्रति शत्रुभावं स्थापितवान् तस्य मनसि। किमर्थं? यत्र यत्र ते पठनसमये वा अन्य विषयेषु वा सर्वत्र युधिष्ठिरः, भीष्मः, अर्जुनः ते एव अग्रे तिष्ठन्तः। अतः एतस्य दुर्योधनस्य मनसि किञ्चित् भेदभावं, कल्मषभावम् उत्पन्नः। तदपि दिनदिनं
इतोपि वर्धनमेव अभवत्। अतः धृतराष्ट्रस्य मनसि दुर्योधनं प्रति बहु प्रेमभावः अस्ति। तदपेक्षया पाण्डुपुत्राणां प्रति प्रेमभावं नास्ति इति न वदामि, परन्तु किञ्चित् अन्यभावः, कल्मषभावः अपि अस्ति। ईर्ष्या इति अत्र वयं वक्तुं शक्नुमः। ईर्ष्यभावः दिनदिने धृतराष्ट्रस्य मनसि उत्पन्नः। क्रोधभावः दुर्योधनस्य मनसि उत्पन्नः। तद् गच्छता काले बहु उन्नत स्थायी मध्ये तस्य वर्धनम् अभवत्। अतः अनन्तरं ये सन्दर्भेषु ये दुष्टकार्याणि अभवन् वयं जानीमः। लक् गृहे यथा तेषां पाण्डवानां मरणं कृते प्रयत्नं कृतवन्तौ। तत्र धृतराष्ट्रस्य भागमस्ति, दुर्योधनस्यपि भागमस्ति। यः गृहं निर्मितवान् सः एव, मम तस्य नाम अहं न जानामि, परन्तु सः एव दुर्योधनस्य समीप मित्रं वा सेवकः आसीत्। सः एव कृतवान्। परन्तु तत्र विदुरः सः धृतराष्ट्रस्य सः अपि अनुजः, सः एव समाचारं दत्त्वा तां पाण्डुपुत्रन् रक्षितवान्। तद् अहं चिन्तयामि प्रथम मुख्य विषयः अस्ति। अनन्तरं एतद् द्यूतक्रीडायां द्रौपदी वस्त्रापहरणं कृत्वा द्यूतक्रीडायां छल कपटेन पाण्डुपुत्राणां कृते अरण्यवासं वा अज्ञातवासं दत्त्वा तत्र अपि तं मारितुं प्रयत्नं कृतवान्। यदि ते अज्ञातवासे कोऽपि तं जानन्ति चेत् इतोपि अरण्यवासम् अज्ञातवासं पुनः भवति इति तादृश ते सर्वे मिलित्वा योजनां रचितवन्तः। एतद् अभवत् बहवः विषयाः ते जानन्ति। पाण्डवाः कौरवाः ये धृतराष्ट्रः दुर्योधनः मिलित्वा शकुनी बहवः जनाः मिलित्वा ये कृतवन्तः इति पाण्डवाः जानन्ति। परन्तु ते कदापि तादृश कल्मष बुद्धि रूपेण ते धृतराष्ट्रं प्रति दुर्योधनं प्रति वा कदापि ते न चिन्तितवन्तः। परन्तु इदानीं कृष्णस्य सन्धिप्रयत्नमपि तिरस्कृत्य यदा दुर्योधनः युद्धम् एव कृत्वा ते राज्यं प्राप्तुं शक्नुवन्ति इति यदा उक्तवान्, तत्र सुई इत्युक्ते नीडल, सुई दट् टिप्, I don't know how to say about that, पर तद् यदा वयं स्थापयामः तन्मात्र भूमि अपि न ददामि, भवतः सन्धि तादृश प्रयत्नं भवति चेत् तदपि न लभते। अहं युद्धं कृत्वा एव ते
राज्यं प्राप्तुं शक्नुवन्ति इति तादृश व्यवहारं एते वयं पूर्वं ये विषयाः बहु दुःखकरविषयाः अभवन् तां वयं दृष्ट्वा दुर्योधनस्य मनोभावाः धृतराष्ट्रस्य महोदय श्रूयते कोऽपि चलवाण्यां श्रूयते अधुना किञ्चित् मध्ये स्थगितम् इदानीम् अनुवर्तते अस्तु अस्तु आम् धृतराष्ट्रस्य निस्सहायस्थितिः किमर्थं तस्य प्रेमभावं दुर्योधनं प्रति अधिकम् अस्ति पाण्डुपुत्राणां प्रति किमपि नास्ति एव इदानीं युद्धभूमौ यद् युद्धम् अभवत् 11 दिने यस्मिन् दिने यः पृच्छति किमर्थं पृच्छति इति वयं चिन्तयामः चेत् सञ्जयं प्रति सः दिव्यदृष्टि प्राप्तवान् अतः अत्र एव स्थित्वा मम पार्श्वे स्थित्वा तत्र युद्धभूमौ किं भवति आर् अभवत् इति ज्ञातुम् इदानीं तस्य मनसि किमर्थम् आशा उत्पन्नः भवति इति चिन्तयामः चेत् सः जानाति अधर्मं कुरुराज्यं पार्श्वे अस्ति वेरेस् अत्र पाण्डुपुत्राणां पार्श्वे धर्ममेव किमर्थं यत्र यत्र ते नष्टं प्राप्तवन्तः ते जानन्ति अपि ते किमपि न उक्तवन्तः धृतराष्ट्रं प्रति एषः दुष्टः भवान् किमर्थं न वदति कदापि युधिष्ठिरः न उक्तवान् युद्धं प्रति अपि किमर्थं धृतराष्ट्रः आगतः केवलं कुन्तेः आज्ञां पालनम् एव उद्दिश्य सः धृतराष्ट्रः तस्य भ्रातॄणां सह अत्र आगतवान् धृतराष्ट्रः किं चिन्तयति धर्मक्षेत्रम् अत्र वयं कुरुभूमिौ धर्मक्षेत्रमिति कुरुक्षेत्रं प्रति कुरुक्षेत्रं कृते नाम किमर्थमति अत्र यज्ञयागादि बहवः अत्र जनाः ऋषयः वा श्रेष्ठजनाः वा सामान्यजनाः वा कृतवन्तः पूर्वं कुरुराजु अपि तत्र एव यज्ञयागादि कार्याणि सः अपि कृतवान् देवताः अपि स्वर्गलोकतः आगत्य तत्र ये यज्ञानि पूजानि कृतवन्तः अतः एव तस्य स्थानम् इदानीं हरियाणा राज्ये तद् अस्ति कुरुक्षेत्र नामे तत्र नाम्ना अतः सः चिन्तितवान् एतद् क्षेत्रं धर्मक्षेत्रं युधिष्ठिरः धर्ममेव आचरति पाण्डवाः अन्य भ्रातः ते अपि तस्य मार्गे चलन्ति अतः एतो भूमौ युद्धं कुर्मः चेत् प्रायः ते ये किमर्थं मम ज्येष्ठपिता वा आम् पितृव्य तस्य पुत्र जनानां प्रति गुरु पितामह बहवः जनाः अत्र अस्ति द्रोणाचार्यः कृपाचार्यः किमर्थं युद्धं कृत्वा तान् मारित्वा किं प्राप्नुमः एतद् सम्यक् न भवति इति चिन्तने
ते अरण्यवासं प्रति गच्छन्ति इति आशा तस्य मनसि आसीत्। अतः एव, परन्तु तस्य मनसि अन्य विषयः अपि अस्ति। अधर्मम् एव अस्माकं अत्र मुख्य किं वदामि, अधर्ममार्गे ये चलन्ति, धृतराष्ट्र आरभ्य तस्य पुत्र ज्येष्ठपुत्र दुर्योधनः अपि सर्वे ये इदानीं युद्धं कर्तुम् आगच्छन्ति, कुरु धृतराष्ट्रं, अतः सः चिन्तितवान् प्रायः धर्मक्षेत्रौ। महामहोदय वदतु महोदय। कालं स्मारयितुमिच्छामि, चिन्ता नास्ति। इदानीं वदामि वा? न न, कालं स्मारयितुमिच्छामि इदानीं, यदि शक्यते शीघ्रं अन्य समाप्यते। एकविषयं, एकनिमिषं निमिषद्वयं भवति वा महोदय? आमां, शीघ्रं समाप्यताम्। अस्तु, इदानीं शीघ्रं समाप्यामि, अतः एव अत्र आगतवान्। अतः सः चिन्तितवान्, प्रायः मम दुष्टपुत्रः दुर्योधनः, अन्य जनाः अपि प्रायः ते धर्मक्षेत्रे किमपि उत्तम विषयं प्राप्य, उत्तम चिन्तनं प्राप्य ते अपि एतद् युद्धम् अत्र एव स्थगित्वा किमपि सन्धिकार्यं कुर्वन्ति इति आशा अपि प्रायः तस्य मनसि उत्पन्ना। अतः एव धर्मक्षेत्रे कुरुक्षेत्रे इति अत्र समवेताः एते सर्वे जे आगताः युत्सव, युद्धं कर्तुम् इच्छव। युद्धं के कर्तुम् इच्छन्तः? पाण्डवाः न, केवलं दुर्योधनः। धृतराष्ट्रः किमर्थं चिन्तितवान्? तस्य सेना बृहत् अस्ति, अतः पाण्डवानां पराजयं सम्भवति इति आशा, परन्तु सः जानाति तद् न भवति इति। अतः एव बहु कालानन्तरम्, इत्युक्ते 11 दिने सः किञ्चित् एङ्ग्जैटि वदामः किल, तस्य मनसि उत्पन्नः, किम् अभवत्, अतः किम् अकुर्वत इति सः सन्ध्यं प्रति एतं प्रश्नं प्रथमश्लोके अपृच्छत्। अत्र समवेताः युत्सवः केवलं ये दुर्योधनस्य प्रति एव सम्यक् भवति। युत्सवः ते पाण्डवाः न सन्ति। युत्सवः मामकाः, इदानीं मामकाः पाण्डवाः, तत्र अपि पार्शियालिटी वदामः किल हिन्दी भाषा, आङ्ग्लभाषायाम्। एषः ज्येष्ठः धृतराष्ट्रः, परन्तु सः विस्मृतः। तस्य अनुजः पाण्डुराजस्य पुत्रः एव एते पाण्डवाः, परन्तु मामकाः उक्त्वा सः इदानीं भेदं तस्य मनसि यद् अस्ति तद् सः उक्तवान्। अतः तस्य मनसि कल्मषमेव अस्ति, केवलं दुर्योधनस्य प्रति एव प्रेम अस्ति, तस्य सेनानां प्रति एव प्रेम आसीत्, परन्तु पाण्डुपुत्राणां प्रति किमपि नास्ति इति अत्र मम भावना, मम चिन्तना अस्ति। अतः एव दुर्योधनः अपि किं कृतवान्? आचार्यं प्रति उपसङ्गम्य, आचार्यं प्रति किमत्र आचार्य किमर्थम् उपसङ्गम्य उक्तवान्? सः जानाति एतद् व्यूढं द्रुपदपुत्रेण रचितं, तद् दुर्भेद्यं, सः द्रोणाचार्य एव तां पाठितवान्, भवान् एव एतं परिस्थितिं निर्मितवान् महोदय, भवान् एव कारणः, इदानीं भवान् एव एतद् भारं स्वीकरोतु इति तस्य मनसि प्रायः चिन्तनमस्ति। किमर्थं? भीतिः आसीत्, पराजयस्य भीतिः तत्र तस्य मनसि निश्चयेन उत्पन्नः आसीत्। अतः
दुर्योधनस्य मनोभावः धृतराष्ट्रस्य मनोभावः इदानीं किञ्चित् एव अहम् उक्तवान्। अधिकम् इतोपि अधिकं वक्तुम् इच्छामि, परन्तु समय अभावकारणेन अत्र एव स्थगयामि। अतः एव युद्धं किमर्थम् अभवत् कुरुक्षेत्रे? केवलं धृतराष्ट्रः दुर्योधन एव मुख्य जनद्वयं कारणेन एव एतद् अभवत् इति मम चिन्तनं। धन्यवादः महोदय। अहं बहु आनन्दम् अनुभूतवान्। भवान् एतद् अवकाशं दत्वा मया कानिचन वाक्यानि वक्तुं भवान् प्रेरितवान्। धन्यवादः। धन्यवादः मित्राणि। नमस्कारः। अस्तु, धन्यवादः महोदय। अस्तु, अनेन अत्र समाप्यते। अत्र यत्किमपि अन्ये केऽपि योजयितुम् इच्छन्ति वा? अत्र भवतां भाषणानि श्रुत्वा मम अपि आनन्दः भवति। अत्र भवन्तः किं चिन्तयन्ति, कीदृशम् अस्य ग्रहणं कुर्वन्ति, एतत् सर्वमपि अहं ज्ञातुम् इदानीं शक्नोमि। उत्तमम् आसीत्। एतादृश अवकाशः यदि अग्रे भविष्यति वयं कर्तुं प्रयत्नं कुर्मः। अतः सर्वदा मम गुरुः, मम आचार्यः वदति, यदा भगवद्गीता जयन्तिः अथवा तादृश भगवद्गीता आचरण उत्सवाः भवन्ति, तदानीम् अस्माभिः यत्किमपि एकं वा श्लोकं भगवद्गीतातः स्वीकृत्य तस्य अर्थं ज्ञात्वा तद् अस्माकं जीवने योजयितुं प्रयत्नं कुर्मः इति सः सर्वदा वदति। तथैव अत्र, अथवा तद् ज्ञानं केवलं पुस्तके एव भवति। प्रतिवर्षं गीताजयन्तीम् आचरामः, अनन्तरं आवर्षं वयम् अन्यत् कार्यं किमपि कुर्मः, पुनः गीताजयन्तीम् अग्रे आचरामः। तथा मास्तु। यत्किमपि यदि गीताशास्त्रं पुस्तकस्य अपेक्षया अस्माकं बुद्धौ एव तत् शास्त्रं विशिष्यते इति कारणेन यावत् शक्यं एकं श्लोकम् अथवा एकं वाक्यम् अथवा एकं पादं, श्लोकस्य एकं पादं वा यत्किमपि रोचते भवद्भ्यः, तदेकं स्वीकृत्य वयं आवर्षं तस्य पालनं कर्तुं वयं प्रयत्नं कुर्मः। अस्तु, अतः गीताशास्त्रस्य पठनेन किं प्रयोजनम् अस्माकं जीवने साक्षात् भवति। अतः केवलं श्रवणम् इत्येव मास्तु, तस्मात् किञ्चित् मननं कृत्वा निधिध्यासनं कृत्वा तस्य पालनमपि वयम् अस्माकं जीवने करिष्यामः इति उक्त्वा अहमत्र समापयामि। ॐ सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ॐ शान्ति शान्ति शान्तिः। अस्तु, धन्यवादः। वयं पुनः मिलिष्यामः।